रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्टाद्यो प्रत्यये पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो रातपदये नमो गणपते ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि त्वं साक्षादात्मासि नित्यम् వాళ్ళక కింద కూర్చున్నారు మోకాళ్ళు వస్తాయి కింద కూర్చుంటే వాళ్ళు కూర్చోవచ్చు మోకాళ్ళు వస్తాయి त्वं सच्चिदानन्दा द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि सर्वं जगदिदं तत्त्वो जायते పోయింది అక్కడ పోయింది అంతే त्वं चत्वारि वा आत्मदानि त्वं मूलाधारा स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम् गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वार परतरः आदेन्दुलसिदं तारेण रुद्धम् एतत्तव स्वरूपम् यकारो पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वाराच्चान्त्यरूपम् बिन्दुरुत्तररूपम् नाथसन्धानम् संहिता सन्धिः सैषा अरे ओम गं गणपतये एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति